संभाषण संदेश संस्कृत मासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चित् पथिकः पादाभ्यां ग्रामान्तरं गच्छन् आसीत्। आतपकारणतः सः श्रान्तः अभवत्। इतोपि अग्रे गमनसमये सः मार्गपार्श्वे एकस्य वृक्षस्य अधः उपविष्टं वृद्धं दृष्टवान्। अग्रे चलितुम् अनिच्छन् पथिकः तं वृद्धं पृष्टवान्, भोः महाशय, सः ग्रामः इतोपि कियत् दूरे अस्ति? मया कियत् दूरं गन्तव्यम् इति। वृद्धः किमपि न उक्तवान्। पुनः पुनः पृष्टः अपि सः किमपि न उक्तवान्। पथिकः कुपितः अभवत्। सः मनसा एव तं वृद्धं निन्दितवान्। ततः अग्रे गन्तुम् उद्युक्तः अभवत्। पथिकः यदा त्रिचतुराणि पदानि अग्रे गतवान् तदा सः वृद्धः तम् उच्चस्वरेण आहूतवान्। पथिकः आश्चर्येण पृष्ठतः दृष्टवान्। तदा सः वृद्धः उक्तवान्, भवता गन्तव्यः ग्रामः इतः क्रोशमितदूरे अस्ति इति। पथिकः तं तर्जयन् उक्तवान्, पूर्वं मया पुनः पुनः पृष्टः अपि भवान् किमपि न उक्तवान्। इदानीं गच्छन्तं मां दृष्ट्वा वदन् अस्ति, किमर्थम् इति। वृद्धः शान्तस्वरेण उक्तवान्, तदा तु भवान् अग्रे चलितुम् इष्टवान् न वा इति अहं न ज्ञातवान्। यदि भवान् अग्रे न चलेत् तर्हि मम उत्तरं व्यर्थं स्यात्। इदानीं तु भवान् चलति इति निर्णयः जातः, अतः उत्तरम् उक्तवान्। यः चलति सः एव गन्तव्यं स्थानं प्राप्नोति। अतः एव उच्यते चरति चरतो भगः इति।